व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् भाषाभाष्ये व्याख्याने। अद्य उपसर्गाच्छन्दसि धात्वरथे इति सूत्रस्य अनन्तरं तस्य भावस्तुतलो इति सूत्रस्य व्याख्यानं भवति। एते द्वे सूत्रे महाभाष्यस्य पंचमाध्यायस्य प्रथमपादे वर्तेते। यतो हि साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य व्याख्यानं प्रचलति। उपसर्गाच्छन्दसि धात्वरथे सूत्रविषये काशिकाकारः अत्र विचारयति। सः कथयति उपसर्गा ससाधने धात्वर्थे वर्तमानात् स्वार्थे वतिः प्रत्ययः भवति छन्दसि विषये। अत्र ससाधने वर्तमानात् उपसर्गात् ससाधने धात्वर्थे वर्तमानात् उपसर्गात् इति कथनं वर्तते। अत्र ससाधने इत्यत्र साधन शब्दस्य किं तात्पर्यम्? यतो हि अत्र एतत् कार्यं वर्तते यत् तत् अत्र साधन शब्दस्य प्रयोगः कदा भवति? यतो हि क्रियामात्रं धात्वर्थः तत्कथं ससाधने इति लभ्यते। धात्वर्थे वर्तमाने इति भवान् कथयति। उच्यते अत्र लभ्यते इह अर्थग्रहणं न कर्तव्यं भवति। धातु इत्येव सिद्धम्। अत्र धातुर्योगे एव तत्र प्रादयः उपसर्गसंज्ञकाः भवन्ति। यदा तत्र उपसर्गात् इत्युच्यते तो साक्षात् उपसर्गात् किमपि प्रत्ययादिकं न भवति इति कृत्वा अत्र उच्यते ससाधने धात्वर्थे वर्तमानात् उपसर्गात् इति कथनं वर्तते। अत्र अर्थे वृत्तिः विज्ञाते। अत्र ससाधन साधनम अत्र कारकम इति भवति। साधनम कारकम ससाधने सकारके धात्वर्थे वर्तमानात् स्वार्थे वति प्रत्ययः भवति। छन्दसि विषये यथा यदुद्गतः निवतो याति वप्सत् उद्गतानि निगतानि च। अत्र यदुद्गतः इत्यत्र उत शब्दात् अत्र वति प्रत्ययः। अत्र उद्गतानि निगतानि इत्यादि अर्थे विद्यमानात् यत् शब्दात् अत्र यति प्रत्ययः। एवं एतस्य सूत्रस्य तात्पर्यं वर्तते। यथा अत्र उत शब्दः अत्र
उद्गति अर्थे वर्तते, अतएव अत्र उद्गता एवं निवत शब्दः निगते अर्थे निद्गतानि निशेषेण गमनं कुर्वाणि गमनं तत्र गमनानि कृतानि एवं वक्तुं शक्यते। एवं उत्कृष्टतया गमनं कृतानि गमनानि कृतानि इत्यर्थः। एवं रूपेण अत्र उद्गतार्थे वर्तमानः यः उत् शब्दः उत् स्वर्गः निगतार्थे वर्तमानः यः अत्र नि शब्दः उपसर्गसंज्ञः, तस्मात् अत्र प्रत्ययः निवतः याति समुद्वतः याति यदुद्वतः याति निवतः याति एवं रूपेण अत्र प्रयोगः भवति इत्थमत्र प्रतिपादितवान् काशिकाकारः। भाष्यकारः एतस्मिन् विषये किं वदति वयं पश्यामस्तावत्। उपसर्गाच्छन्दसि धात्वर्थे इत्यत्र धात्वर्थे इत्युक्तं वर्तते। तर्हि धात्वर्थे इत्यत्र अर्थग्रहणं किमर्थम् इति प्रश्नः भवति। केवलं सूत्रम् एतदेव स्यात् उपसर्गात् छन्दसि धातौ अर्थ इति ग्रहणं मास्तु। उच्यते धातुर्वै शब्दः शब्दे कार्यस्य असंभवात् अर्थे कार्यं विज्ञास्यते। व्यवहारे किमस्ति तत्तदर्थबोधनाय शब्दप्रयोगः भवति। व्याकरणशास्त्रे कार्यं यद् भवति तत् शब्दे एव, अतएव तत् शब्दशास्त्रम् इत्युच्यते। किन्तु यस्य शब्दस्य अर्थः लोके प्रसिद्धः नास्ति स शब्दः व्यवहाराय न प्रयुज्यते। यतोहि व्यवहारे सर्वेपि शब्दाः प्रयुज्यमानाः अर्थबोधनाय प्रवर्तन्ते इति व्यवहारे दृश्यते। अतएव अत्र अर्थग्रहणं कृतम् इति धिया अत्र प्रश्नः अर्थग्रहणं किमर्थम् उच्यते धातुर्वै शब्दः शब्दे कार्यस्य असंभवात्, अर्थात् केवलं शब्दे तत्र व्यवहारः न भवति, अर्थबोधनाय शब्दव्यवहारः। यदा तत्र यदर्थं यम यम अर्थम यह शब्दः कथयति तस्मिन् अर्थ शब्दस्य प्रयोगः भवति। अतः केवलं शब्दे अर्थात् तत्र बोधकत्व रहिते शब्दे कार्यस्य असंभवात् अर्थे कार्यं विज्ञास्यते, अर्थात् अर्थे कार्यं भवति। प्रश्नः भवति यदा अर्थग्रहणं क्रियते तर्हि धात्वर्थे इति भवति। उपसर्गात् धात्वर्थे वर्तमानात् उपसर्गात् छन्दसि अत्र वति प्रत्ययः भवति इत्यर्थः स्यात्। किन्तु शब्दे कार्यस्य संभवात् अर्थे कार्य तत्र विज्ञास्यते। अत्र तु यः अत्र शब्दः वर्तते अत्र तो अत्र किं करणीयमस्ति उच्यते पूर्वम् एवमेव ज्ञातव्यो भवति यद् धात्वर्थः कः भवति, कः धात्वर्थः। भाष्यकारः कथयति क्रिया धात्वर्थः। अत्र धातुर्वै शब्दः इति प्रतीकमादाय कैयटः कथयति तत्र अर्थग्रहणम् अंतरेण अर्थस्य ग्रहणं न स्यात् इति भावः। अर्थात् यावत् अर्थशब्दस्य ग्रहणं
सूत्रेण भवति तावत् धातु शब्देन धातु तत्र आनपूर्वी रूपः एव धातु शब्दः अत्र प्रयुक्तः स्यात् यस्य तत्र आवश्यकता नास्ति अपि तु धात्वर्थस्य एव धात्वर्थः क्रिया भवति क्रिया बोधनाय धातु प्रयोगः भवति तो येनाभिप्रायेण प्रश्नः तेनैव रूपेण तत्र उत्तरमपि भवति अतएव शब्दे कार्यस्य असंभवात् अर्थे विज्ञास्यते इति लिखितं वर्तते भाष्ये यतो हि वति प्रत्ययस्य अत्र तत्र धातुः वाच्यः उपपद्यते इति सामर्थ्यात् धातु सहचरितः अर्थः आश्रयितव्यः इति तात्पर्यं वर्तते शब्दे कार्य संभवात् अर्थे कार्यं विज्ञास्यते अग्रे तावत् लिखति नैवति प्रत्ययस्य धातुः वाच्यः उपपद्यते सामर्थ्यात् धातु सहचरितः अर्थः आश्रयष्यते इत्यर्थः वति प्रत्ययस्य वाच्यः धातुः नास्ति अपि तु सामर्थ्यात् धातु सहचरितः अर्थः अत्र आश्रयणीयः अथवा धातुर्वै शब्दः शब्दे कार्यस्य इत्येकः ग्रन्थः एव अयम् इति इत्यपि तात्पर्यम् एकः ग्रन्थः नाम धातुर्वै शब्दः शब्दे कार्यस्य असंभवात् अत्र शब्दे कार्यस्य असंभवात् अर्थे कार्यं विज्ञास्यते इति लिखितं भगवता भाष्यकारेण प्रयोजनमत्र विचार्यते इदं तर्हि प्रयोत्तरपदलोपः यथा विज्ञायेत धातुकृतः अर्थः धात्वर्थः अत्र उत्तरपदलोपः धातुकृतः अर्थः धात्वर्थः अत्र कृतशब्दस्य लोपः भवति धातुकृतः अर्थः धात्वर्थः प्रश्नः भवति कः पुनः धातुकृतः अर्थः वर्तते साधनम् यद्यपि क्रियाजनकत्वं कारकत्वं क्रियाभावात् तत्र कारकमपि न स्यात् अतः अत्र धातुकृतः अर्थात् धात्वर्थः कः पुनः धातुकृतः अर्थात् साधनं किं प्रयोजनं साधने अयं भवान् लिंग सांख्याभ्यां योक्ष्यते भवान् अर्थात् तत्र उच्यते कः पुनः धातुकृतः साधनं किं प्रयोजनं साधने अयं भवान् लिंग सांख्याभ्यां योक्ष्यते अर्थात् साधने विषये एव अत्र यः शब्दः सः शब्दः लिंग संख्याभ्यां योक्ष्यते लिंगेन युज्यते संख्यया युज्यते उद्गतानि इति उद्गतः निगतानि इति निगतः अत्र विग्रहः दत्तः वर्तते निवतः उद्गतः इत्यस्य अत्र वति प्रत्ययः उद्गतानि इति उद्गतः उद्गतार्थे वर्तमानः यः उत शब्दः निगतार्थे वर्तमानः यः नि शब्दः नि उपसर्गः उत उपसर्गः तस्मात् अनेन सूत्रेण वति प्रत्यये कृते सति उद्गतः निगतः इति रूपो निष्पद्यते अग्रे तावत् विचारः भवति स्त्री पुंसाभ्यां वत्युपसंख्यानम् स्त्री पुंसाभ्यां वति प्रत्ययस्य उपसंख्यानं कर्तव्यम् अर्थात् स्त्री शब्दात् पुंस शब्दात् अत्र वति प्रत्ययः भवति स्त्रियात् तुल्यं वर्तते स्त्रीवत् पुंसात् तुल्यं वर्तते पुल्लिङ्गः अग्रे तावत् उच्यते किं पुनः कारणं न सिद्ध्यति किं कारणं तत्र वति प्रत्ययः स्त्री शब्दात् पुंस शब्दात् न स्यात् उच्यते इमौ नयस्नयौ प्राग्भवनात् इत्युच्यते तौ विशेषौ विहितौ तो एवं अत्र उच्यते यत् अत्र
स्त्री पुंसाभ्याम वत्युपसंख्यानं कृतं स्त्रीवत् पुंवत् स्त्रिया तुल्यम स्त्रीवत् पुंसा तुल्यम इति पुंवत् किं पुनः कारणं न सिद्ध्यति इमौ नयस्नयौ प्राग् भवनात् इत्युच्यते। प्राग् भवनात् एते भवन्ति तौ विशेष विहितौ सामान्य विहितं वतिं बाधयताम् एवं नयस्नौ साम तत्र प्रागभाव प्राग् भवनात् इत्युच्यते। इमौ नयस्नौ प्राग् भवनात् इत्युच्यते। तौ विशेष विहितौ सामान्य विहितं च वतिं बाधयताम् अर्थात् नय प्रत्ययः स्नय प्रत्ययः अत्र प्राग् भवनात् इत्युच्यते। फलतः अत्र विशेष विहितौ सामान्य विहितं च यद् वर्तते तत्र प्राग् भवनात् नयस्नौ इत्युच्यते। विशेष विहितौ सामान्य विशेष विहितौ एतौ नयस्नौ तर्हि एतौ किं कुर्वतः सामान्य विहितं वतिं बाधेयाताम् अर्थात् सामान्य शास्त्रस्य विशेष शास्त्रेण बाधा भवति इति कृत्वा अत्र सामान्य शास्त्रं भवति। अत्र वति प्रत्ययः विशेष शास्त्रं भवति यत् न स्नौ इति प्रत्यय विधायकं सूत्रम् एवं रीत्या अत्र वतिं प्रबाध्य अत्र न स्न इति प्रत्ययोः विधानं भवति इति कस्यचित् कथनं वर्तते एकदेशिनः। तद्विषये भाष्यकारः वदति नैष दोषः अत्र दोषः कश्चन नास्ति। कथमिति चेत् उच्यते आचार प्रवृत्तिर्ज्ञापयति नहि वत्यर्थे नय स्नयौ भवतः इति यदं स्त्रियः पुंवस् इति सूत्रं निर्दिशति। तात्पर्यं किं वर्तते एतस्य कैयटकथनस्य उच्यते आचार्य प्रवृत्तिर्नाम आचार्येण तथा सूत्रस्य सूत्रस्वरूपस्य प्रकटनम् एवमेव अत्र आचार प्रवृत्ति नय वत्यर्थे नय स्नौ भवतः अत्र वत्यर्थे नय स्न इत्यस्य प्रयोगः न भवति। यदि स्त्रियः पुंवत् इति निर्देशं करोति एवमपि स्त्रीवत् इति न सिद्ध्यति तदा उच्यते योगापेक्षं ज्ञापकम्। स्त्री पुंसाभ्याम इति योगौ वत्यर्थे न प्रवर्तते इति एतस्य अर्थस्य पुंवत् इति ज्ञापकात् इत्येवं रूपेण अत्र विकल्पितं वर्तते। तो इत्थम् एतस्य सूत्रस्य अर्थात् उपसर्गात् छन्दसि धात्वर्थः इति सूत्रस्य व्याख्यानं सम्पद्यते भगवता भाष्यकारेण व्याख्यातम्। अधुना अग्रे सूत्रं वर्तते तस्य भावस्त्वतलौ। एतत् सूत्रं प्रसिद्धं सूत्रं वर्तते सर्वत्र एतस्य आवश्यकता प्रायः भवति। तस्य भावस्त्वतलौ इत्यत्र विचारयति काशिकाकारः। सः कथयति तस्य इति षष्ठी समर्थात् अर्थात् प्रातिपदिक संज्ञकात् षष्ठ्यन्तात् भावः इत्यस्मिन् अर्थे त्वत्प्रत्ययः तल प्रत्ययः इति एतो प्रत्ययो भवतः। एवं अत्र उच्यते भवतः अस्मात् अभिधान प्रत्ययौ इति भावः। तो अत्र किं भवति अत्र उच्यते तस्य इति षष्ठी सामर्थ्यात् इति भाव इति उक्तमेव। भावः इत्यस्मिन् अर्थे त्वतल एतौ प्रत्ययो भवतः अस्मात् अभिधान प्रत्ययौ इति भावः अर्थात् अस्मात् अभिधान प्रत्ययौ भवतः शब्दस्य प्रवृत्ति निमित्तं भाव शब्देन उच्यते। तो एवं एतस्य व्याख्यानं भवति। अग्रे तावत् तत्र उच्यते शब्दस्य प्रवृत्ति निमित्तं भाव शब्देन उच्यते। शब्दस्य प्रवृत्ति निमित्तं अत्र भाव शब्देन उच्यते। अश्वस्य भावः अश्वत्वम् अश्वता, गोः भावः गोत्वं गोता,
अत्र अश्व शब्दात् गो शब्दात् अत्र तस्य भावस्तोतलो इति सूत्रेण त्व प्रत्ययः भवति अथवा तल प्रत्ययः भवति तदा अश्वस्य भावः औष्वम् एवमेव यथा अत्र अश्वस्य भावः शत्वं भवति एवं अश्वतापि भवति यतोहि त्व इति प्रत्ययस्य विधानं वर्तते भवति तल प्रत्ययस्य भवति तलन्तं स्त्रियाम् इति रीत्या तत्र स्त्रीलिङ्गं भवति एवं गोत्वं गोता इत्यपि तथैव वर्तते इत्थं तस्य भावस्तोतलो इति सूत्रस्य व्याख्यानं भवति काशिकादृष्ट्या अधुना वयं भाष्यदृष्ट्या एतद्विषये विचारं कुर्मः तस्य भावस्तोतलो इति सूत्रविषये भाष्यकारः भवति स्त्रीपुंसभ्यां त्वतलो रूपसंख्यानम् अर्थात् स्त्रीशब्दात् पुंसशब्दात् अत्र त्व प्रत्ययः तल प्रत्ययः इति एतौ प्रत्ययौ पूर्वं भवतः स्त्रीपुंसाभ्यां त्वतलो संख्यानं कर्तव्यम् स्त्रियः भावः स्त्री भावः एवं उच्यते स्त्री शब्दात् पुंस शब्दात् त्व प्रत्ययस्य तल प्रत्ययस्य उपसंख्यानं करणीयम् स्त्री भावः स्त्रीत्वं स्त्रीता अर्थात् यदा त्वल प्रत्ययः त्व प्रत्ययः तदा स्त्रीत्वं यदा अत्र तल प्रत्ययः तदा स्त्रीता एवं पुंभावस्य पुंस्त्वं पुंस्ता इति भवति पुंस शब्दः पातीति पुमान् पाधातोः डुमुसुन् प्रत्ययः भवतेन पुंस शब्दानि प्रस्तुते तत्र स्वादिकारे कते सति अत्र तत्र तस्य भावस्तोतलो इति सूत्रेण अत्र त्व प्रत्यय कृते सति पुंस्त्वं तल प्रत्यय कृते सति पुंस्ता इति प्रयोगः भवति किं पुनः कारणं न सिद्ध्यति अर्थात स्त्री शब्दात् पुंस शब्दात् यथा अन्येभ्यः शब्देभ्यः त्व प्रत्ययस्य तल प्रत्ययस्य विधानं भवति तथैव स्त्री शब्दात् पुंस शब्दात् अपि स्यात् भिन्नतया कथनस्य का आवश्यकता वर्तते कश्चन प्रश्नः भवति किं पुनः कारणं सिद्ध्यति इति भाष्यकारः तदैव दोते तत्प्रश्नः उच्यते किं कारणं न सिद्ध्यति इमौष्णौ प्राग्भवात् इत्युच्यते तो अत्र विचारः भवति यत् इमौ न स्नयौ प्राग्भवनात् इत्युच्यते अत्र नय प्रत्यय स्नय प्रत्यय प्राग्भवनात् इत्युक्ते धान्यानां भवने क्षेत्र इति सूत्रात् प्राक् इत्यर्थः एतेषां तत्र प्रवृत्तिर्भवति विशेष विहितौ सामान्य विहितौ तोतलौ बाधेयाताम् अत्र किं स्यात् विशेष विहितौ यौ तोतलौ तौ सामान्य विहितौ तोतलौ एतयोः तत्र बाधेयाताम् इति कश्चन तत्र प्रश्नः समागतः तस्य समाधानं वदति भाष्यकारः एकदेशी पक्षितया वावचनं च कर्तव्यं किं प्रयोजनः न स्नयौ अपि यथा स्यात् नय प्रत्ययः अत्र अनय प्रत्ययः अपि तो एवं अत्र एतस्यापि प्रयोजनं तथा भगवान् भाष्यकारः अत्र उत्पादितवान् अग्रे तावत् उच्यते वावचनं च कर्तव्यम् एवं अग्रे उच्यते वावचनं च कृते किं प्रयोजनं न स्नौ अपि यथा स्यात् न स्न इति प्रत्ययोपि यथा स्यात्
तत्र भवेत्। एवमेव अत्र वा वचनं च इति वार्तिकस्य स्वरूपं प्रतिपादयति इति स्वस्य व्याख्यानं विदधाति भाष्यकारः। वा वचनं च कर्तव्यं किं प्रयोजनं न स्नयौ अपि यथा स्यातां स्त्रीभावास्त्रैणं पुंभावः पौंसनम्। अत्र भावार्थे एते प्रत्ययः अत्र शय प्रत्ययः भवति इत्यर्थः। अत्र वा वचनम् इति प्रतीकमादाय अत्र कैयटः कथयति अन्यथा अर्थान्तरे सावकाशयोः नयस्नयोः उपसंख्यान विहितायां विशिष्टार्थ विषयाभ्यां त्वत्तलभ्यां बाधा स्यात्। किं तात्पर्यं वर्तते? अन्यथा अर्थान्तरे सावकाशयोः, अन्यस्य अर्थस्य विषये सावकाशयोः, नयस्नयोः, नय प्रत्यय स्नय प्रत्यय, एतयोः उपसंख्यान विहिताभ्यां विशिष्टकर्ताभ्यां किमुच्यते अत्र? अर्थात अर्थान्तरे अत्र अर्थान्तरे सावकाशयोः नयस्नयोः उपसंख्यान विहिताभ्यां विशिष्टार्थ विषयाभ्यां त्वत्तलभ्यां बाधा स्यात्। अत्र बाधा भवति। अत्र बाधा एवं अग्रे तत्र उच्यते अपवाद समावेशाद् वा सिद्धम्। अपवाद समावेशाद् वा सिद्धम्। एतत् यथा इमनिज प्रवृत्तिभिः अपवादैः समावेशो भवति एवं आभ्याम् अपि भविष्यति। यदा इमनिज प्रत्ययः तो तलौ प्रबाध्य प्रवर्तते तथैव अत्रापि इमनिज प्रवृत्तिभिः अपवादैः सह समावेशः एतस्य भवति एवं आभ्याम् अपि भविष्यति। आभ्यां नाम नयस्नय आभ्याम् एतस्य स्यात्। अत्र भाष्यकारः अग्रे पठति नैव ईश्वरः ज्ञापति नापि धर्मसूत्रकारः पठन्ति इमनिज प्रवृत्तिभिः अपवादैः समावेशः भवति। अर्थात कस्यचित् आचार्यस्य तथा कथनं नास्ति। यतो हि प्रभावकारकं वचनं किं भवति? यस्य वचन विषये कश्चन गरिमा भवति। अतएव अत्र कथयति यतो हि धर्म विषये प्रयोग विषये तत्र प्रमाणं भवति धर्मसूत्र भवन्ति धर्मसूत्रकाराः। एवमेव अत्र कथयति नापि धर्मसूत्रकाराः पठन्ति नैव ईश्वरः अज्ञापति। ईश्वरः नाम ईश्वरः तत्र शास्त्रमिति वक्तुं शक्यते अथवा ईश्वरो नाम यः स्वामी कश्चन वर्तते कस्यचित्। स्वामी स्वामी इत्यनेन यः शिष्यः तस्य कृते गुरुः एव स्वामी पिता एव स्वामी भवति। कश्चन कस्यचित् क्षेत्रे तस्य अभ्यन्तरे कार्यं करोति चेत् सरिता तस्य स्वामी भवति। तो तत्र तेषां वचनम् अनुलङ्घनीयं भवति इति कृत्वा अत्र तथा कथनं वर्तते यत् अत्र नैव ईश्वरः आज्ञापति नापि धर्मसूत्रकाराः पठन्ति इमनच प्रवृत्तिभिः अपवादैः समावेशः भवति। इमनच प्रवृत्तिभिः अपवादैः एतस्य समावेशः भवति सामान्यशास्त्रस्य। एवं अत्रापि तथैव उच्यते यत् इमनिच प्रभृतिः अपवादैः समावेशो भवति किं तर्हि आचत्वात् इत्यस्मात् यत्नादिमनिच प्रभृतिभिः अपवादैः समावेशो भविष्यति। आचत्वात् इत्यस्मात् यत्नात्
आस्त्वात् इत्यस्मात् यत्नात् इमनिच प्रभृति भी अपवादै समावेशः भवति न च एतौ अत्राभ्यन्तरौ वर्तेते अतः अत्र कार्यं न भवति इति समाहितम्। एतावपि भाष्यकारः अग्रे कथयति अरे एतौ अपि अभ्यन्तरौ वर्तेते कथम् अपवाद सदेशा अपवादाः भवन्ति। अपवादाः कथं भूताः भवन्ति अपवाद सदेश सदेशः नाम समानदेशाः अपवाद समानदेशाः अपवादाः भवन्ति अपवाद सदेशाः अपवादाः भवन्ति नाम अपवाद सदेशाः अपवादाः भवन्ति। अत्र एतच्चैव वयं न जानीमः अपवाद सदेशाः अपवादाः भवन्ति। भगवान् कथयति प्रतिपादयति अपवाद सदेशाः अपवादाः भवन्ति किन्तु अपवाद सदेशाः अपवादाः भवन्ति इति विषये वयं न जानीमः एतस्य तात्पर्यं किं भवति। भाष्यकारः कथयति अग्रे यत् अपि च कुतः एतत् एतौ अत्र एतावपि अत्र अभ्यन्तरौ न पुनः पूर्वौ वा स्यातां परौ वा। एतौ न स्नयौ अत्र अभ्यन्तरौ वर्तेते न पूर्वौ वर्तेते न च परौ वर्तेते इत्थं कुतः इति प्रश्नः जायते। एवं तर्हि वक्ष्यते उच्यते आचत्वात् अर्थात् च कारणस्य प्रयोजनं नयस्नाभ्यामपि समावेशः भवति। अचत्वात् इत्यत्र चकार करणस्य प्रयोजनं नयस्नाभ्याम समावेशो भवति एव अर्थः तत्र तादृशं तस्य नामकरणं वर्तते। अत्र विषये कैयटस्य प्रतिपादनं यद् वर्तते तद्विषये किञ्चित् अस्माभिः चिन्तनीयमस्ति। भाष्यकारः नैवेश्वरः आज्ञाप्यते नापि धर्मसूत्रः तत् नैव ईश्वरः इति प्रतीकमादाय कथयति। ईश्वर भयात् विरुद्धमपि अनुष्ठीयते। ईश्वर भयात् स्वामी भयात् अथवा ईश्वर भयात् अपि तो ईश्वर भयात् विरुद्धमपि अनुष्ठीयते। तो एतत् अत्र ईश्वर शब्देन स्वामी उपलक्ष्यते। यतो हि स्वामी तत्र स्वामिनः आज्ञा अनुल्लङ्घनीया भवति इति कृत्वा तत्र विरुद्धमपि कथयति चेत् सापि आज्ञा पालनीया भवति स्वामिनः ईश्वरस्य इति कथनस्य आशयः। अतएव अत्र कैयटः कथयति ईश्वर भयात् विरुद्धमपि अनुष्ठीयते नापि धर्मसूत्रकाराः पठन्ति इति विषये उच्यते। तेषां हि वचनम् अदृष्टार्थे प्रमाणं तेषां धर्मसूत्राणां वचनम् अदृष्टार्थे प्रमाणं वर्तते। एतेन दृष्टार्थः भावः उक्तः अर्थात एतस्य न दृष्ट प्रयोजनं वर्तते न च अदृष्ट प्रयोजनं वर्तते। अतः दृष्टादृष्ट प्रयोजनाभावः। यज्ञात् इति प्रतीकमादाय कैयटः कथयति नयस्नयौ चासौ यत्नौ न व्याप्रियेते अर्थात नय प्रत्यय स्नय प्रत्यय। अत्र कैयटः अग्रे कथयति अत्र यत्नादिति प्रतीकमादाय नयस्नयौ चासौ यत्नो न व्याप्रियेते। तो नयस्नयोः चासौ यत्नः असौ यत्नः नयस्नयोः न व्याप्रियते अर्थात तस्य तत्र व्याप्तो न भवति। आचत्वात् इत्यस्मात् सूत्रात् ऊर्ध्वमात्व संशनात् नयस्नयोः असन्निधानात्। अत्र उच्यते
नयस्नयोः चासौ यत्नः न व्याप्रियते आचत्वात् इत्यस्मात् सूत्रात् ऊर्ध्वं तत्र ऊर्ध्वं मा त्व संशोधनात् नयस्नयोः असन्निधानात् नयस्नयोः तत् असन्निधानमेव नास्ति। अग्रे तावत् तत्र एतावप्यत्राभ्यन्तरौ इति प्रतीकमादाय प्राग्भवनात् प्रतिसूत्रम् उपस्थानात् त्वतलवादैः इमनिजादिभिः समानदेशौ नयस्नौ इत्यर्थः। प्राग्भवनात् प्रतिसूत्रस्थपानात् अत्र एवं अत्र प्रतिपाद्यते यत् प्राग्भवनात् प्रतिसूत्रम उपस्थानात् प्राग्भवनात् अर्थात धान्यानां भवने क्षेत्रे इति सूत्रात् प्राक् प्रतिसूत्रम उपस्थानात् अधिकारत्वात् प्रत्येकं सूत्रेण सह तस्य संबंधः भवति। तो त्वतलापवादैः इमनिजादिभिः समानदेशौ नयस्नयौ। तो त्वतल इत्यनयोः तो अत्र किं क्रियते यत् समानदेशौ नयस्नौ इत्यर्थ। अत्र प्राग्भवनात् प्रतिसूत्रम् उपस्थानात् त्वतलापवादैः इमनज्भिः समानदेशौ नयस्नौ भवतः इति तात्पर्यं वर्तते। अग्रे तावत् एतच्चैव न जानीमः इति यत् प्रतीकं वर्तते अपवाद सदेशः वादा भवन्ति इति। एतस्य व्याख्यानम् अत्र कैयटः करोति। विध्यधिकार परिभाषा रूप संभवात् अन्यतम रूप निश्चयाभावात् अर्थात विधि सूत्रम एतत् अधिकार सूत्रम वा एतत् परिभाषा सूत्रम वा एतत्। तो विध्यधिकार परिभाषा रूप संभात तो ही विधि विषये अधिकार विषये परिभाषा विषये त्रयस्य स्वरूपम एतत् त्रितयस्य स्वरूपम अत्र संभावितं भवति। अतएव अत्र परिभाषा रूप संभवात् अन्यतम रूप निश्चयाभावात् वयं न जानीमः। एतत् सूत्रं किम् अत्र ज्ञान अज्ञान विषये कारणं किम् अस्ति तत् कारणम् अत्र उपस्थापयति। यद् परिभाषा रूप विध्यधिकार परिभाषा रूप संभवस्य भावात्। तो एवं रीत्या अत्र एतस्य व्याख्यानं विदधाति यत् विद्याधिकार परिभाषा रूप संभवात् अन्यतम रूप निश्चयाभावात् तत्र अधिकार पक्षे कार्यकाल परिभाषा पक्षे च प्रतिसूत्रं प्रत्यर्थं च उपस्थानात् स्यात् अनयोः अभ्यन्तरत्वम् भवति। यदा तु प्राग्भवनात् ये अर्थाः तान् अपेक्ष नयस्नौ विधीयेते यथा उद्देश्यं वा तर्हि अत्र वर्तते तो अत्र कैयटः प्रतिपादयति यत्र तत्र अधिकार पक्षे कार्यकाल परिभाषा पक्षे च प्रतिसूत्रं प्रत्यर्थं च उपस्थानात् स्यात् अनयोः अभ्यन्तरत्वम् अनयोः अत्र नयस्नयोः अत्र अभ्यन्तरत्वं भवति। तथा च ण्यदयः अर्थविशेषलक्षणात् उपलक्षणापवादाभ्यन्तरत्वम् एवं अत्र व्याख्यानं भवति एतस्य। अत्रैव अग्रे कैयटः कथयति यदा तु प्राग्भवनाद् ये अर्थाः तान् अपेक्ष नयस्नौ विधीयेते यणादेशं वा आगमने आश्रियते तत्र किं भवति तदा यथोद्देशं वा परिभाषा आश्रियते। यथोद्देश विषये परिभाषा
एवं अत्र विचारः अत्र जायते। अग्रे तावत् भाष्यकारः कैयटः वदति यथोद्देशं वा परिभाषा श्रियते तदा नास्त्यनयोः अभ्यन्तरम्। यदा यथोद्देश पक्षं स्वीक्रियते यथोद्देशं वा परिभाषा श्रियते तदा नास्त्यनयोः अर्थान्तरत्वम् अनयोः अभ्यन्तरत्वं नास्ति, क्षम्यताम्। तथा च ण्या अर्थविशेषलक्षणात् अणापवादाः इति पूर्ववितषेधसूत्रमपि प्रसिद्धं वर्तते। इत्थम् अत्र विचारः कश्चन जातः, अग्रेपि तस्मिन् विषये भूयान् विचारः क्रियते सर्वेभ्यो। तत्र विचारः अत्रैव विरम्यते, यतो हि अग्रेपि भूयान् विचारः वर्तते। तस्य सर्वस्य विचारस्य अत्र प्रतिपादनं सम्भवं नास्ति इति कृत्वा अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।